महाभारतं गोग्रहणम्। भीष्मस्य कृपाचार्यस्य च हितवचनस्य अनन्तरं त्रिगर्तराजः रथबलस्य अधिपतिः सुशर्मा दुर्योधनम् एवम् उक्तवान्। मित्र, मत्स्यदेशस्य राजा विराटः अस्माकं देशस्य उपरि बहुवारम् आक्रमणं कृतवान् आसीत्। अधुना तस्य पराक्रमी सेनाधिपतिः कीचकः गन्धर्वैः हतः इति कारणेन मत्स्यदेशः दुर्बलः जातः अस्ति। यदि भवान् इच्छति तर्हि वयं मिलित्वा मत्स्यदेशस्य उपरि आक्रमणं करिष्यामः। कौरवाणां त्रिगर्तानां च बलस्य पुरतः मत्स्यदेशेन निश्चयेन पराजयः अङ्गीकरणीयः एव। ततः यथेष्टं गाः अन्याः सम्पत्तीः च लुण्ठयितुं शक्नुमः। तेन भवतः बलमपि वर्धिष्यते, अस्माकं देशस्य शत्रुभयम् अपि न भविष्यति इति। सुशर्मणः अभिप्रायं कर्णः अपि पुष्टीकृतवान्। तदा दुर्योधनः, दुःशासन, भवान् युद्धार्थं सैन्यं सज्जीकरोतु। प्रथमं सुशर्मा त्रिगर्तसैन्येन सह मत्स्यदेशस्य एकस्मिन् पार्श्वे आक्रमणं कृत्वा गोसमूहम् अपहरिष्यति। अपरस्मिन् दिने वयम् अन्यस्मिन् पार्श्वे आक्रमणं करिष्यामः इति अनुजम् उक्तवान्। निश्चितयोजनानुसारं सुशर्मा बहुलसप्तमीतिथौ सैन्येन सह जैत्रयात्रार्थं प्रस्थितवान्। अष्टम्यां कौरवाणां सेना अपि युद्धार्थं प्रस्थिता। तावती काले पाण्डवानाम् अज्ञातवासस्य अवधिः अपि समाप्तः आसीत्। कीचकस्य मरणेन विराटः बलहीनः जातः अस्ति इति चिन्तयन्ती सुशर्मणः सेना धैर्येण विराटस्य लक्षशः गाः आक्रम्य वशीकृतवती। त्रिगर्ताः अस्माकं गाः वशीकृतवन्तः सन्ति, तान् सम्मुखीकृत्य गाः रक्षणीयाः इति गोपालकः आगत्य विराटम् उक्तवान्। अनुक्षणं विराटः सैन्यम् एकत्रीकृत्य अनुजैः शतानीकमदिराक्षसप्रभृतिभिः सह युद्धाय सिद्धः अभवत्। स्वस्य आधीन्ये विद्यमानाः धर्मराज भीम नकुल सहदेवाः अपि युद्धं कर्तुं समर्थाः इति ज्ञात्वा सः तेभ्यः अपि चतुरः रथान् सज्जीकृतवान्। विराटसेनया त्रिगर्तसेनायाः सम्मुखीकरणसमये एव विलम्बः जातः आसीत्। उभयोः सेनयोः मध्ये घोरं युद्धं प्रवर्तमानम् आसीत्। तावती काले अन्धकारः प्रसृतः। तस्मिन् एव समये सुशर्मा युद्धं कुर्वन्तं विराटराजं सजीवं बद्धवान्। विराटराजस्य सेना एतस्मात् भीता। तदा धर्मराजः भीमम् उद्दिश्य, अनुज, स्वपरिचयः अन्यैः यथा न ज्ञायेत तथा व्यवहरन् भवान् त्रिगर्तैः सह युद्धं कृत्वा विराटराजं मोचयित्वा आनयतु इति उक्तवान्। भीमः अग्रजस्य आदेशानुसारं सुशर्मणा सह युद्धं कृत्वा तं दमयित्वा बद्ध्वा विराटं च मोचयित्वा आनीतवान्। भीमेण बद्धं त्रिगर्तं सुशर्मणं धर्मराजः तथैव विमुक्तवान्। अहं जयं प्राप्तवान् अस्मि इति राजभवनं प्रति वार्तां प्रेषयित्वा विराटराजः त्रिगर्तैः नीतं गोसमूहं यावत् प्रत्यानयन् आसीत् तावता अन्यस्यां दिशि कौरवाः आक्रमणं कृत्वा तत्र विद्यमानाः गाः सर्वाः वशीकृतवन्तः। एतां वार्तां ज्ञातवान् गोपालकानां नायकः रथेन विराटनगरं गत्वा राजकुमारेण भूमिञ्जयेन मिलित्वा, राजकुमार, कौरवाः अस्माकं 600 गाः अपहृतवन्तः सन्ति। भवान् महावीरः इति सर्वे राजानः वदन्ति। अतः
भवता इदानीम् आगत्य अस्माकं गाः रक्षणीयाः, अपि च कौरवाणां सैन्यं धूलिसात् करणीयम् इति विज्ञापितवान्। उत्तरकुमारः इति नाम्ना प्रसिद्धः भूमिञ्जयः तदा महिलानां मध्ये उपविष्टः आसीत्। अतः आत्मानं वास्तविकतया एव पराक्रमिणं मन्यमानः सः, भोः, भवता चिन्ता न करणीया, अहं लीलया युद्धं कृत्वा भवतः गाः मोचयिष्यामि। किन्तु युद्धतन्त्रज्ञः कश्चित् सारथिः मम नास्ति, अतः योग्यं सारथिम् अन्विष्य आनयतु तावत् इति उक्तवान्। तस्मिन् समये उत्तरं परितः विद्यमानाभिः महिलाभिः सह बृहन्नलावेशधारी अर्जुनः अपि आसीत्। सः गणनां कृत्वा ज्ञातवान् यत् अज्ञातवासावधिः समाप्तः अस्ति इति। अतः सः रहसि द्रौपदीम् उक्तवान्, प्रिये, भवती उत्तरकुमारं वदतु यत् अहं कदाचित् अर्जुनस्य सारथिः आसम्, अपि च तस्मात् प्रशंसाम् अपि प्राप्तवान् अस्मि इति। द्रौपदी लज्जया एव उत्तरस्य समीपं गत्वा बृहन्नलां सारथिं करोतु इति सूचितवती। बृहन्नला नपुंसकः इति उत्तरकुमारः यदा सन्दिहानः आसीत्, तथा द्रौपदी पुनः उक्तवती, बृहन्नलायाः सारथ्यम् अस्ति चेत् भवान् निश्चयेन जयं प्राप्स्यति इति। तदा उत्तरकुमारः अस्तु इति अङ्गीकृतवान्। पश्चात् अग्रजस्य प्रार्थनानुसारम् अनुजा उत्तरा बृहन्नलाम् उपगत्य, भवती युद्धे मम अग्रजस्य सारथिः भवतु इति प्रार्थितवती। अर्जुनोऽपि एतत् अङ्गीकृत्य कौरवैः सह युद्धं कर्तुं सिद्धस्य उत्तरस्य सारथिः भवितुं सज्जः अभवत्। तदा उत्तरा तस्याः सख्यः च बृहन्नलां निवेदितवत्यः, भवन्तौ युद्धे भीष्मद्रोणादीन् सर्वान् जित्वा तेषां मृदूनि वस्त्राणि अस्माकं पाञ्चालिकानां निमित्तम् आनयताम् इति। तदा अर्जुनः हसन् उक्तवान्, उत्तरः जयति चेत् निश्चयेन आनेष्यामि इति। पश्चात् तयोः रथः प्रस्थितः। उत्तरः अर्जुनम् उक्तवान्, बृहन्नले, अस्माकं रथं शीघ्रम् एव कौरवसेनाभिमुखं नयतु। अस्माभिः अविलम्बेन युद्धे जित्वा गाः मोचनीयाः, राज्यं प्रतिगन्तव्यं च इति। उत्तरस्य सूचनानुसारम् अर्जुनः रथं वेगेन नीतवान्। यदा तौ श्मशाने शमीवृक्षस्य समीपे गच्छन्तौ आस्ताम्, तदा दूरात् एव समुद्रसदृशी कौरवसेनादाभ्यां दृष्टा। सेनायाः सञ्चारेण उद्गता धूलिः नभोमण्डलम् आवृतवती आसीत्। तद्दृष्ट्वा उत्तरः भयकम्पितः धैर्यच्युतः च अभवत्। आहो, अहम् एतां सेनां जेतुं शक्नोमि किम्? देवताः अपि एतां जेतुं न शक्नुवन्ति। मम पिता त्रिगर्तैः सह युद्धार्थं गतः इति कारणेन राजभवने अहम् एकाकी अवशिष्टः अभवम्। भीष्मद्रोणादिभिः सह विद्यमानान् एतान् अहम् एकाकी सम्मुखीकर्तुं निश्चयेन न शक्नोमि। बृहन्नले, अनुक्षणं रथं प्रतिनिवर्तयतु इति प्रलपन् उक्तवान् उत्तरकुमारः। तस्य वचनं श्रुत्वा अर्जुनः, राजकुमार, भयं मास्तु, जयं प्राप्य एव आगमिष्यामि इति भवान् महिलानां पुरतः प्रतिज्ञां कृतवान् अस्ति। यदि पलायनं क्रियते तर्हि शत्रवः भवन्तं दृष्ट्वा उपहसिष्यन्ति। अतः अस्माभिः केनापि प्रकारेण शत्रवः जेतव्याः एव। अहं तु तथैव न प्रतिगमिष्यामि इति वदन् रथम् अग्रे नीतवान्। तदा उत्तरकुमारः, कौरवाः मां दृष्ट्वा हसन्तु, अस्माकं गाः नयन्तु वा, अन्तःपुरस्त्रियः मां दृष्ट्वा हसन्तु नाम
अहं तु युद्धं न करिष्यामि इति उक्त्वा रथात् उत्प्लुत्य धनुः बाणान् च क्षिप्त्वा नगराभिमुखं प्रति धावितवान्। युद्धे जयः न प्राप्यते चेत् मरणं वा प्राप्तव्यम्, किन्तु पृष्ठं प्रदर्श्य युद्धरङ्गात् एवं पलायनं न करणीयम् इति वदन् अर्जुनः अपि रथात् अवतीर्य उत्तरकुमारस्य पृष्ठतः धावितवान्। बृहन्नलावेशं धृतवन्तं तम् अर्जुनम् इति अजानन्तः कौरवाः उच्चैः हसितवन्तः। तदा अर्जुनः उत्तरकुमारं शिखायां गृहीतवान्। कृपया मां त्यजतु इति याचमानं तम् उत्तरं बलात् रथस्य समीपम् आनीय, भोः भवान् रथं चालयतु, अहं कौरवैः सह युद्धं कृत्वा गाः मोचयिष्यामि इति उक्त्वा तम् उन्नीय रथस्य उपरि उपवेशितवान्। रथः यदा शमीवृक्षस्य समीपम् आगतः तदा अर्जुनः उत्तरकुमारम् उक्तवान्, भोः भवतः एतानि अस्त्राणि सर्वाणि निष्प्रयोजकानि सन्ति। भवान् एतं वृक्षम् आरोहयतु। अस्य उपरि पाण्डवाः स्वस्य अस्त्राणि गोपितवन्तः सन्ति। तेषु अर्जुनस्य गाण्डीवम् अपि अस्ति। वृक्षम् आरुह्य आवरणम् अपसार्यते चेत् भवता सर्वाणि अस्त्राणि दृश्यन्ते, तानि अवतारयतु इति उक्तवान्। वृक्षम् आरुह्य बन्धम् उत्पाट्य अस्त्राणि दृष्ट्वा आश्चर्यचकितः अभवत् उत्तरकुमारः। सः अनुकम्पया उक्तवान्, कपटद्यूतस्य कारणतः राज्यभ्रष्टाः पाण्डवाः द्रौपदी च कुत्र कथं सन्ति इति न ज्ञायते इति। तदा अर्जुनः, अहमेव अर्जुनः, भवतः राज्ञः आस्थाने विद्यमानः कङ्कः एव धर्मराजः, पाचकः वललः एव भीमः, अश्वरक्षकः एव नकुलः, गोपालकः एव सहदेवः, कीचकस्य मरणस्य कारणीभूता सैरन्ध्री एव द्रौपदी इति उक्तवान्। किन्तु आदौ उत्तरः अर्जुनस्य वचने न विश्वसितवान्। तदा अर्जुनः स्वस्य सर्वाणि नामानि उक्त्वा प्रत्येकं नाम कथम् आगतम् इत्यपि विवृतवान्। तदा उत्तरकुमारः अर्जुनं नमस्कृत्य, भोः मम भाग्येन एव अद्य मया भवतः परिचयः प्राप्तः। अज्ञात्वा मया अनुचितं किमपि उक्तं स्यात् तत्सर्वं भवता क्षन्तव्यम्। इतः परं मम भयम् एव न भविष्यति। अधुना रथः कुत्र नेतव्यः, आदिशतु तावत् इति उक्तवान्। अर्जुनः सर्वाणि आयुधानि उत्तरद्वारा रथे स्थापितवान्। अधुना शत्रून् अहं कथं नाशयामि इति पश्यतु भवान् इति वदन् अर्जुनः स्वस्य गाण्डीवं हस्तेन स्वीकृतवान्। हस्ते विद्यमानानि कङ्कणानि निष्कास्य केशान् ग्रन्थिरूपेण बद्ध्वा उत्तरदिशि मुखं कृत्वा सः अस्त्राधिदेवताः ध्यातवान्। पश्चात् गाण्डीवस्य ज्यां बद्ध्वा धनुष्टङ्कारम् उत्पादितवान्। पश्चात् उच्चैः शङ्खध्वनिम् अपि कृतवान्। सः शङ्खध्वनिं श्रुत्वा उत्तरकुमारः एव भीतः अभवत्। तादृशं शब्दं सः ततः पूर्वं कदापि न श्रुतवान् आसीत्। स्वसमीपम् आगच्छन्तं रथं दृष्ट्वा द्रोणाचार्यः दुर्योधनम् उक्तवान्, तत्र आगच्छन् योद्धः अर्जुनः एव इति। तदा दुर्योधनः सन्तोषेण, अहो अस्माकं सौभाग्यम्, अज्ञातवासस्य समाप्तितः पूर्वम् एव अर्जुनः अस्माभिः दृष्टः अस्ति। अतः पाण्डवैः पुनश्च 12 वर्षाणि यावत् वनवासः करणीयः इति उक्तवान्। तच्छ्रुत्वा द्रोणः उक्तवान्, यदि अवधिः न समाप्तः स्यात् तर्हि अर्जुनः अस्माकं पुरतः आगतः न अभविष्यत्। अतः अस्माभिः अधुना युद्धविषये प्रथमं चिन्तनीयम्। अर्जुनः तु गाः विना न प्रतिगमिष्यति इति। तदा भीष्मः अपि उक्तवान्,
दुर्योधन प्रतिपञ्चवर्षं 2 अधिकमासौ भवतः पाण्डवैः यापितेषु 13 वर्षेषु 5 मासाः 12 दिनानि च अधिकानि आगतानि सन्ति। अतः तानि अविहाय गणयामः चेत् ज्ञायते यत् पाण्डवानाम् अज्ञातवासस्य अवधिः समाप्तः अस्ति इति। तज्ज्ञात्वा एव अर्जुनः युद्धाय आगतः अस्ति। युद्धे जयः वा पराजयः वा इति न ज्ञायते। अतः युद्धं वा करणीयम्। पाण्डवेभ्यः न्यायसम्पत्तं राज्यं वा दातव्यम्। एतस्मिन् विषये भवान् अधुना एव निर्णयं करोतु इति। भीष्मस्य वचनं श्रुत्वा अहं तु पाण्डवेभ्यः राज्यं न दास्यामि। अतः भवन्तः युद्धाय सज्जाः भवन्तु इति उक्तवान् दुर्योधनः। तर्हि पादभागं सैन्यं स्वीकृत्य भवान् प्रतिप्रस्थानं करोतु। अन्यत् पादभागात्मकं सैन्यं गाः स्वीकृत्य भवतः पृष्ठतः आगमिष्यति। अवशिष्टार्धसैन्येन सह अहं द्रोणः कर्णः अश्वत्थामा कृपः च अर्जुनं सम्मुखीकरिष्यामः इति उक्तवान् भीष्मः। भीष्मस्य सूचना सर्वैः अङ्गीकृता। दुर्योधनः सेनया सह प्रतिप्रस्थितवान्। तदा भीष्मः सैन्यस्य व्यूहं रचयन् केन केन कुत्र कुत्र स्थातव्यम् इति सूचितवान्। व्यूहाकारेण स्थितस्य कौरवसेनस्य पुरतः अर्जुनस्य रथः आगतः। तदा अर्जुनः उत्तरकुमारम् उक्तवान्, बाणप्रयोगार्थं योग्ये स्थले रथं स्थापयतु। सः दुर्मार्गी दुर्योधनः कुत्र अस्ति इति अहम् अवलोकये तावत्। यदि अहं तं जेष्यामि तर्हि सर्वे जिताः इव एव भविष्यन्ति इति। अर्जुनः उत्तरकुमाराय द्रोणं भीष्मं कर्णम् अश्वत्थामानं कृपं च दर्शितवान्। किन्तु दुर्योधनः तेन कुत्रापि न दृष्टः तेषां मध्ये। पश्चात् दूरे गच्छन्तं दुर्योधनं दृष्ट्वा उत्तर दुर्योधनः स्वप्राणान् रक्षितुं गोभिः सह हस्तिनापुरं प्रति प्रस्थितवान् अस्ति। भवान् रथं दुर्योधनस्य दिशि नयतु। अहं तम् अवरुध्य गाः मोचयिष्यामि इति उक्तवान् अर्जुनः। अर्जुनः सर्वान् वीरान् दृष्ट्वा अपि किमर्थम् अन्यस्यां दिशि गच्छन् अस्ति इति ज्ञातवान् कृपाचार्यः। अर्जुनः दुर्योधनम् आक्रान्तुं गच्छन् अस्ति। दुर्योधनः एकः एव अर्जुनं सम्मुखीकर्तुं न शक्नोति। अतः वयम् अपि तस्य साहाय्यार्थं गच्छाम इति उक्तवान्। अनुवर्तते।